अस्तु महोदय। इदानीं मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा सेव्यतामक्षयो धीराः श्रिये चामृताय च। नमः सर्वेभ्यः श्रोतृभ्यः। अमरकोशं पठन्तः स्मः। तस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं क्रमेण नवषष्टितमः पाठः प्रवृत्तः। सप्ततितमः च श्लोकः दृष्टः। इदानीं सः श्लोकः आसीत्। अस्योद्यानं चैत्ररथं पुत्रस्तु नलकूबरः कैलासस्थानम् अलका अलकापूः विमानं तु पुष्पकम् इति। इदानीं तावत् सप्ततितमस्य पाठस्य आरम्भः भवति, किञ्च एकसप्ततितमं पद्यम् अद्य वयं पठामः। तत्र अग्रे श्लोकः स्यात् किन्नरः किं पुरुषः तुरङ्गवदनो मयूः विधिर्नाशेवधिः भेदा विधिर्नाशेवधिः भेदाः पद्मशङ्खादयो निधेः इति। तत्र इदानीं चत्वारि किन्नरस्य नामानि पठ्यमानानि वर्तन्ते। किन्नरः, किं पुरुषः, तुरङ्गवदनः, मयूरः, कुबेरस्य दूताः एते भवन्ति, अतः एतेषाम् अत्र उल्लेखः कृतः अस्ति। तर्हि किन्नर किन्नर इति शब्दस्य व्युत्पत्तिं पश्यन्तु। तत्र एकम् किञ्चित् कुत्सितो वानरः, कुत्सितः किञ्चित् अथवा कुत्सितः यः नरः। किङ्क्षेपे अनेन समासः भवति। किम् इत्यस्य नर इत्यनेन सह समासः भवति। किन्नरः इति साध्यते। तत्पुरुषविहितः एषः। हम्म। एवं किं पुरुषः, किं पुरुषः स्यात् नाम भवति। किन्नरः किं पुरुषः तुरङ्गवदनः मयूरः एतत् सर्वं भवति। पर्यायवाचक एते सर्वेपि शब्दाः पर्यायशब्दाः अथवा संज्ञाशब्दाः सन्ति। कस्य? किन्नरस्य। आम्। किं नाम एवं किं पुरुषः नाम किं पुरुषः इत्यत्रापि तत्र किञ्चित् पुरुषः वा कुत्सितः पुरुषः वा इत्येवं विग्रहः करणीयः। कुत्सा च, कुत्सा नाम तत्र कौत्स्यं, निन्दा। हम्म। कस्यचिन्नरमुखाश्वकायत्वात् नाम सः, तस्य मुखम् अश्ववत् अस्ति, अपि च मुखात् गलदेशात् अधः सः नरवत् अस्ति। यथा हयग्रीवः अपि श्रूयते खलु कश्चन अवतार, तद्वत् कस्यचित् नरमुखाश्वकायत्वात्, कस्यचित् अश्वमुखनरशरीरत्व पश्यन्तु। नरमुखाश्वकायत्व कस्यचित् अश्वमुखनरशरीरत्वात्। मुखमस्ति अश्ववत्, शरीरं नरवत् अस्ति। हम्म। अतः तत्र कुत्सा गम्यते। कुत्सा नाम निन्दा गम्यते। कीदृशः एषः प्राणी, न? कीदृशः एषः जीवः इति दृष्ट्वा, एवम् आदौ एव दृष्ट्वा अथवा विचिन्त्य अनुभवन्ति जनाः। अतः सः किं पुरुषः, हम्म, अथवा किन्नरः इति उच्यते। अग्रे मेदिनीकोशस्य पङ्क्तिं लिखति। किं लिखति? अथ किं पुरुषो लोकभेदकिन्नरयोः पुमान्। किं पुरुषशब्दः
लोकभेदार्थे किन्नरार्थे च प्रयुज्यते पुल्लिङ्गे इति। लोकभेदेन अत्र किं विवक्षितं तत्तु द्रष्टव्यम् इति अस्ति। ततः तुरङ्गवदन इति अस्ति। तुरङ्गस्य इव वदनम् अस्य। एवं विग्रहः क्रियते। बहुव्रीहिः भवति तुरङ्गवदनः। तुरङ्गः नाम स एव अश्वः इति। कुबेरस्य ये किन्नराः सन्ति तेषां मुखम् अश्ववत् अस्ति इति भावः। सम्यक् मयुः इत्यपि उच्यते। मिनोति डुमीय प्रक्षेपण इति धातोः भृमृषिङ् इत्यादि सूत्रद्वारा उ इत्युः नाम उ इति प्रत्ययः भवति। तर्हि मि उ धातोः गुणः ए मे उ अयादेशः मय उ मयु विनात् विनोति दीङान् ल्यप्ते इति आत्वन्तु बहुलकान् नाम गुणादयो बहुलमित्युक्तं खलु। अतः बहुलग्रहणसामर्थ्यादेव मीनाति विनोति इत्यनेन उत्तम प्रकृते रक्षन्तव्य आत्वं प्रकृते न भवति। अन्यथा तत् मयुः इति रूपं न सिद्ध्यति इति। हैमकोशस्य एकं वाक्यं लिखति मयूर् मयूर्मृगाश्वमुखयोः इति। मृगार्थेऽपि अश्वमुखार्थेऽपि मयुशब्दः प्रयुज्यते इति हैमकोशे उक्तम् अस्ति। एवम् इमानि चत्वारि नामानि किन्नरस्य भवन्ति। स्पष्टानि वा मान्याः? सम्यक्। तर्हि महोदय महोदय हा क्षम्यतां महोदय, अत्र प्रथमं पङ्क्ति यः प्रथमः शब्दः अस्ति किञ्चित्। हा महोदय अत्र किञ्चित् इत्यस्य कः विवक्षः? किञ्चित् किञ्चित् नाम ईषत् इति। ईषत् नरः सः पूर्णतया नरः न। किञ्चित् अव्ययम् अस्ति तत्र ईषदर्थे। अन्यथा तु विशेष्यनिघ्नता यदि स्वीकर्ण्यते तर्हि कश्चन नरः इति वक्तव्यमासीत्। अतः किञ्चिदेकम् अव्ययमपि अस्ति खलु तद्विषये तदस्ति तथा अस्ति। किञ्चित् कुत्सितो वा नरः। वा इत्युक्ते वा इत्युक्ते अथवा पुनः महोदय अग्रे अपि अ, अत्र अस्ति अथः किं पुरुषो। अथ अत्र को अर्थः? अथ कुत्र? अत्र महोदय अथः किं पुरुषो लोकभेद किन्नरयोः पुमान्। हा अथ अथ नाम तद् अथ इति आरम्भः आरम्भार्थे अस्ति अथ शब्दः अथवा मङ्गलार्थे अपि भवेत्। तत्र मेदिनीकोशे द्रष्टुम् अथ शब्दस्य बहवः अर्थाः सन्ति तेषु कोऽपि अर्थः स्वीकरणीयः। पृथक्तया अर्थः अत्र नास्ति। अथ नाम वाक्यारम्भे अपि अथ इति प्रयुज्यते तथा अस्ति। सम्यक्। श्लोकसङ्ख्या का अस्ति महोदय? एकसप्ततिः। एकसप्ततिः। एकसप्ततिः अस्तु। हम्म, तथा अस्ति। निधिर्नाशेवधिः इत्युच्यते अग्रे। अत्र द्वे नामनि सामान्यनिधेः सन्ति स्तः। तत्र पश्यन्तु द्वे सामान्यनिधेः इति। निधिः तत्र उर्दू मध्ये वदन्ति खलु खजाना तादृश अर्थे। तर्हि नितरां धीयते इति। धायः धा धातुः नियुपसर्गपूर्वकात् धा धातोः कि प्रत्ययः
उपसर्गे घोः किः इति अस्ति सूत्रम्। अतः निधाकि निधाइ धातोः आकारलोपः आतुलोपे इति च निधइ निधि इति शब्दः सिद्धः भवति पुल्लिङ्गे भवति एषः विधिर्ना न अर्थात् पुल्लिङ्गः पुल्लिङ्गे अस्ति एषः शब्दः। नितरां दधाति पोषयति अनेन निधीयते वा धि धारणे सम्पदादित्वात् तत्र सम्पदादित्वात् क्विप् स्यात् खलु धि धारणे इति यदि स्वीकृतः तर्हि तस्य दीर्घः अपि स्यात् हलिच इति सूत्रं किमपि द्रष्टव्यम्। आगमशासनस्य अनित्यत्वान्न तुक् न क्विपि परतः धी धातु स्वीकृतश्चेत् तुक् स्यात् खलु निधिक् इति स्यात् तर्हि निधित् इति स्यात् तर्हि आगमशास्त्रं नित्यतया न प्रवर्तते लक्ष्यानुरोधेन प्रवर्तते अतः तुक् न भवति इति अत्र उच्यते। नितरां दधाति पोषयति अनेन इति यदि व्युत्पत्तिः स्वीकरणीया तर्हि तु अत्रापि कि प्रत्ययः एव वक्तव्यः। यतः नि उपसर्गपूर्वकात् धा धातोः कि प्रत्यये सति एव निधीति शब्दः अनया व्युत्पत्त्यापि सिद्ध्यति। निधीयते वा एवं चेत् अत्र धी इति धातु स्वीकृतः वर्तते ततः क्विति सति निधि निधि शब्दः दीर्घप्रसङ्गः नास्ति क्षन्तव्यः निधि। पश्यन्तु पुनः वदामि भ्रमः मास्तु नितरां ददाति पोषयति अनेन इत्यत्र तु नियुक्तर्गुरुवात् धा धातोः कि प्रत्यये सति एवमपि व्युत्पत्त्या निधिशब्दः सेत्स्यति धातोः आरोपादिकं कृत्वा। अन्या व्युत्पत्तियुक्ता निधीयते वा अथवा निधीयते तर्हि नियुक्तर्गपूर्वकात् धी धातुः एकः कश्चन अस्ति धारणार्थकः तस्मात् क्विति क्विपः सर्वलोपः ततः निधीति शब्दः सिद्ध्यति। तुक् तु न भवति तत्र हेतुः उक्तः एव इति एकं नाम। द्वितीयं नाम अस्ति शेवधिः। शम् अर्थात् कल्याणम् इति भवति खलु अथ अथ शिवं मङ्गलम् त्रिशे अर्थात् कल्याणे अथवा मोहे वा अवधिः एवं व्युत्पत्तिः उच्यमाना अस्ति। तर्हि तत्पुरुषे कृतिबहुलम् इत्यनेन शे इत्यत्र या सप्तमी अस्ति तस्याः अलुक् भवति अतः शे शेवधिः एकक्षणं मोहे वा अवधिः तर्हि तु शेवधिः पूर्वरूपम् अत्र अवगन्तव्यम्। अवधि शब्दः एकः अस्ति खलु मोहे वा अवधिः अवधिः नाम परिधिः सीमा तर्हि शे अवधि अत्र पूर्वरूपेण तर्हि शेवधि इति शब्दः सिद्ध्येत् समासे च सन्धिकार्यं नित्यम् शेवधि अलुक्तुक्तः एव अन्यः अपि प्रकारः उच्यते यद्वा शेते अनेन इति शेवं तत् किं सुखं शेवशब्दः साधितः इणशीभ्यां वन् इण धातोः वन् प्रत्यये शी धातोः वनि सति शेव इति शब्दः सिद्धः इति एतस्य सूत्रस्य कथने अभिप्रायः। शेवं धीयते अस्मिन् न सुखं धीयते अस्मिन् तत्र धा धातुः यः अस्ति जौहोत्यादिकः रुधाय धारणपोषणयोः इति तर्हि शेव उपपदे धा धातुः कर्मण्यति करणे चेत् किः अनेन अधिकरणार्थे धीयन्ते अस्मिन् सप्तमी अस्ति खलु अधिकरणार्थे कि प्रत्ययः भवति अतः शे शेव धा कि आलोपादिकं पूर्वत् कि इत्यस्य इ अवशिष्यते शेवधि एवमपि शेवधि शब्दः सिद्धः भवति। तो खजाने के ये दो नाम निधि शेवधि स्पष्टम्। महोदय तत् किन्नरः इति तु अ, कस्य उल्लेखः अस्ति तत्र?
किन्नर तत्तु देवानां वा? किन्नरस्य अस्य किं कुबेरस्य दूतविशेषः। ओ, पूर्वस्मिन् कक्षायाम् अस्तु, पूर्वस्यां न न कक्षायां। अद्य उक्तवान् कुबेरस्य हम्म। दूतस्य चत्वारि नामानि सन्ति, तस्य दूतः अस्ति, सः ओ, किन्नरः वा किन्नरः किं दूतः भवेत्। अस्ति वा? अस्तु अस्तु आम् आम् महोदय, अस्तु। ओ, तुरङ्गवदनस्य। तस्य निधिः इति अपि अस्तु। हा एतत्तु सामान्यतया निधिः, न कुबेरः धनसम्बद्धः अस्ति खलु। धनस्य अपि खजाना भवति खलु। खजाना कृते आङ्ग्ले किं वदेम? निधिः। ट्रेजरी, ट्रेजरी ट्रेशर, हाँ? ट्रेजरी हाँ? ट्रेजर। ट्रेजरी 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 ट्रेजरी। हाँ, ट्रेजरी। सम्यक् सम्यक्। अच्छा, अद्य ट्रेजरी शब्दस्य मया अर्थः ज्ञातः। महोदय, परन्तु पूर्वस्मिन् श्लोके कुबेरस्य तत्र उद्यानं तत्सर्वम् उक्तं, तस्मिन् तु किन्नर इति शब्दः न उक्तः किल? कुबेरस्य विमानम् इति उक्तं। न न न, तत्तु तस्य विमानं, तस्य पूः इत्यादिकम् पुरी, आसीत्। अलकापुरी इति अस्ति। हम्म, कुबेरस्य स्थानं कैलासः इति वदति वा? तत्रापि एवम् कैलासः एवम् न न अस्ति। तथा महोदय, अस्ति। महोदय तस्मात् पूर्वं यत् श्लोकः अस्ति आम् ऊन् सप्तितं तत्र किन्नरेश इति प्रथमं किन्नर ईश किन्नराणां किन्नर ईशः, अस्तु अस्तु, तत्र स्वामी तदपि इति। स्वामी। तदपि तत्र अस्ति। वयं पठितवन्तः महोदय। अतएव तस्य एषः दूतः भवति। दूतः तु सेवकः एव भवति खलु। यः दूतः तस्य कृते, यः अस्माकं दूतः तस्य वयं स्वामिनः, तद्वदेव अत्रापि। यतः वेतनं दद्मः खलु दौत्याय, दौत्यं कर्तुं। भवतु। इदानीं निधिः यः अस्ति तस्य कृतेपि किमपि वदन्ति। निधिविशेषस्य अपि इमानि नामानि भवन्ति, नाम तस्य भेदाः सन्ति। निधिविशेषस्य प्रत्येकं भेदाः एवं सन्ति। पद्मा, पद्मः, शङ्खः इत्यादयः। आदिशब्देन किमस्ति तत् पश्यामः व्याख्याने। निधेः, पद्मशङ्खादयः निधेः भेदाः भवन्ति। तर्हि पश्यतु, पद्मा अर्थात् लक्ष्मीः अस्मिन् अस्ति इत्यर्थे। मतुबर्थे, नाम मतुबर्थः एषः, तदस्य अस्ति अस्मिन् इति मतुः। अर्षादिभ्यो अचित्यनेन अच् भवति मतुबर्थकः। पद्मा अच्, पद्मा अ, यस्य इति चित्यनेन आलोपः, पद्म अ पद्म इति सिद्ध्यति। ततः शङ्ख, शाम्यति, अम्बु, दुःखं वा, धमातेन अनेन। हम्म? यदि शङ्ख, शङ्खं वयं धमामः, धमा, धमास्थाने धमादेशः भवति खलु। धमामः इति शुद्धः प्रयोगः खलु। ध्मा शब्दाग्निसंयोगयोः इति अस्ति धातुः। धमति, धमतः, धमन्ति, धमादेशः भवति तेन, पाघ्राध्मा इत्यनेन प्रायः। एकक्षणं पश्यामः। धमति, धमतः, शङ्खं दध्मौ पृथक् पृथक् इति अस्ति खलु गीतायां, तत्र धमा धातुरेव। अबे आजा भाई, इतना समय काहे लगाते हो। हाँ, हाँ, कहीं आ रहा है। हम्म हम्म धमा शब्दाग्निसि, हाँ धमाम, सम्यक् प्रयोगः कृतः। पाघ्राध्ना स्थापना इत्यनेन अत्र धमादेशः भवतु। एषः विषयः यद्यपि अत्रत्यः न जिज्ञासावशात्। हा, अस्तु।
धमातेन क्तान्तमस्ति धमातम् इति तु नाम शाम्यति अम्बु दुःखं वा। अम्बु नाम जलं, दुःखं च। शाम्यति, शान्तिं गच्छति, यदि तस्य वयं धमनं कुर्मः। हम्म? अतः एषः शङ्खः भवति। शमेः खः इति उणादिसूत्रं वर्तते। शं धातोः ख प्रत्यये सति मकारस्य अनुस्वारः परसवर्णादिकं कृत्वा शङ्खः इति सिद्ध्यति। समीचीनं। ततः अग्रे किं कथयति? आ, हम्म, शङ्खः कम्बौ, कम्बु अर्थे भवति निधेः, मेदे स्यान्, निधेर्मेदे स्यात्, निधेः मेदः, पाठभेदः द्रष्टव्यः किञ्चित्। भेदे म नास्ति, तद् भ अस्ति। निधेर्भेदे स्यात् नाम शङ्खशब्दः कम्बर्थे अपि भवति, निधेः भेदार्थे अपि भवति। स्यात् अग्रे किमुक्तम्? स्यान्नख्यामलिकास्थनि। नख्यामलिका, नख्यामलिकास्थनि। अ, इति हैम, हेमे अस्ति, हेमकोशे अस्ति इति हेमः इति कश्चन पाठः अत्र दृश्यते, पाठभेदः दृश्यते। तर्हि कम्बौ निधेर्भेदे स्यात्, नख्यां, नखी काचित् न ज्ञायते, नख्याम् अलिकास्थनि, एतेन किं विवक्षितं तदपि द्रष्टव्यम्। यदि एवमेव विभागः, यदि नख्य, नख्य अमलिकास्थनि तथा तु न स्यात्। आस्थन शब्दः तस्य सप्तमी विभक्तेः एकवचनम्, आस्थनि, अस्य प्रकृतिप्रत्ययः द्रष्टव्यः। हम्म, हेमकोशे एवम् अस्ति। एकक्षणम्। अस्थन् न, तर्हि किमस्ति? मलिका, मलिका कश्चन शब्दः अस्ति वा? मलिका शब्दः अपि पृथक्तया न दृश्यते। तर्हि अलिका स्यात् वा? नख्याम् अलिका, अलिका इति पश्यामः। अलिका तु सिद्ध्येत, अलि शब्दात् अलिका सिद्ध्येत, परन्तु अलिकास्थनि इत्यनेन किं विवक्षितं न ज्ञायते। भवतु। वलने दिनभागे च नागभेदे, वलनार्थे दिनभागार्थे, दिनस्य भागविशेषार्थे अपि च नागभेदार्थे अपि एषः शङ्खशब्दः श्रूयते। अग्रे किं कथयति? शब्दार्णवकोशस्य पङ्क्तिं कथयति। पद्मः अस्त्रियां महापद्मः, पद्मशब्दः स्त्रीलिङ्गे न भवति। महापद्म शङ्खो मकरकच्छपौ, शङ्खशब्दः नाम एतेषु एतेषु अर्थेषु भवति। मुकुन्दकुन्दनीलाश्च खर्वश्च निधयो नव, ओ, नवनिधयः प्रयुक्ताः सन्ति। अतएव आदिशब्दस्य विवरणम् अस्ति यत् शङ्खादयो निधेः इत्युक्तं खलु। आदिशब्दस्य एतद् विवरणम् अस्ति, नाम निधयः एते भवन्ति। पद्मः, महापद्मः, शङ्खः, मकरः, कच्छपः, मुकुन्दः, कुन्दः, नीलः, खर्वः, आ, एते नवविध निधयः सन्ति, खजानों के 9 नाम है। इति शब्दार्णवः विधिविशेषस्य प्रत्येकम्, नाम निधेः एवं रीत्या इमानि नामानि सन्ति इति अत्र विशेषः। आं मान्य। कश्चन प्रश्नः? महोदय, अत्र शाम्यति अम्बु, हा, शाम्यति अम्बु इति को अर्थ? तद् द्रष्टव्यं, पौराणिकप्रसङ्गः स्यात् कदाचित्। तस्य शङ्खनादेन समुद्रस्थ विद्यमानं जलं यदस्ति तत् शान्तिं गच्छति वा इति द्रष्टव्यम्। अथवा अन्यः अपि किमपि अन्यविधमपि लाजिक् भवितुमर्हति, चिन्तनीयं कया दृष्ट्या अम्बुनः शान्तिः भवति। अम्बुशब्देन अत्र जलमेव गृहीतं यदि अस्ति तर्हि। पुनः अत्र धमात् इति
समन्वय दुःखम इति शब्देन सह अथवा भिन्न अर्थ? हाँ, दुःखञ्च दुःखम शामयति पुनश्च दुःखधमात् हाँ अपि करोति। हाँ आम् आम्, दुःखमपि शाम्यति, दुःखस्यापि शान्तिं करोति इति। धमातेन, यदि धमातः स्यात् एषः शंखः, शंख को बजाने से, धमातेन अर्थात बजाया हुआ जो शंख है, शंख जब बजाते हैं, शंख जब बजता है तो ध्वनि आती है ना, तो जब शंख के बजाने से शाम्यति, शांत हो जाता है पानी अथवा दुख, हाँ, अथवा जिसके बजाने से, एवं वक्तव्य, यस्य धमातेन, जिसके बजाने से जल और दुख दोनों शांत हो जाते हैं, वो शंख कहलाता है, एवं वक्तव्य। शमे खा, अतः शमधातु अत्र शान्त्यर्थकः अस्ति खलु, अतः। अत्र शमे खः खः इति प्रत्यय कर्तु आम्, अर्थे। कर्तृर्थे उणादिप्रत्ययः खलु एषः, अस्तु। उणादिप्रत्ययः। उणादयः तु कृतप्रत्ययाः एव भवन्ति, उपशमः, तदेव शान्ति। पुनः महोदय, एवं। अत्र पूर्वस्मिन् पङ्क्ते यः धा धातु अस्ति, हम्म, अत्र धायि अन्ते विसर्ग अस्ति। एवं रीत्या अपि धातोः निर्देशः कर्तुं शक्नुमः। तदेव प्रकृतिवदनुकरणं भवति। परिभाषा सा पठिता भवता, श्रुता कदापि? श्रुता महोदय, भवान् एव एकवारं पाठितवान्। आम् आम्, कौमुद्याम् अपि तत्र अन्यत्र या कक्षा चलति तत्रापि सद्यः एव पाठिता अस्ति। तर्हि धातूनां निर्देशार्थं, धातूनां मूलप्रकृतिः या अस्ति तस्याः अनुकरणं क्रियते। अनुकरणं धातुवत् दृश्यते, परन्तु तस्मिन् धातुत्वं न भवति निर्देशार्थं तावदेव। अतः तद् अनुकृतं यदस्ति तत् अर्थवत्वात् प्रातिपदिकत्वं भजते, अतः एतेषां प्रातिपदिकरूपेण रूपाणां प्रयोगः क्रियते। यथा दो दध्खो, दो अर्थात् दः, द धातोः, दा धातोः इत्यत्र अर्थः। अथवा एतदस्ति खलु विज इट्, अथवा गाङ्कुटादिभ्यो ङित्, गाङ्कुटादिभ्यः, कुटादिभ्यः, कुट आदयः। तर्हि समासे तत्र कुट धातुः प्रयुक्तः अस्ति, समासः तु प्रातिपदिकानामेव भवति। अतः अनुकरणेन एवं सिद्ध्यति। सम्यक्, उत्तमम्। तर्हि भवतु, स्वर्गवर्गः एतावता अस्माकं सम्पन्नः। सप्ततिः, एकसप्ततिः च पाठाः जाताः, न न, सप्ततिः पाठाः जाताः, एकसप्ततितमः च श्लोकः सम्पन्नः, एवं खलु? पश्यामि पश्यामि, अग्रे व्योमवर्गः अस्ति खलु? आं मन्ये, सत्यं, सप्ततितमः पाठः सम्पन्नः, एकसप्ततितमः च श्लोकः 70, सम्पन्नः। हाँ, 70तमः पाठः। अग्रिमः वर्गः, सत्यं सत्यम्, अग्रिमः व्योमवर्गः। व्योमवर्गः तु लघुः अस्ति खलु, एकम्, अत्र तु एकः एव श्लोकः प्रायः, एकम् अथवा श्लोकद्वयम्। श्लोकद्वयं प्रायः महोदय, इति व्योमवर्गः तावदेव। श्लोकद्वयमस्ति, परन्तु ततः दिग्वर्ग, द्वितीयश्लोकः तु बृहदस्ति। ततः दिग्वर्गे प्रवेक्ष्यामः। अस्तु, एकः वर्गः सम्पन्नः, एकः वा समापितः अस्माभिः। अस्तु, अग्रेपि पठामः, चिन्ता मास्तु, मन्दं मन्दं भवतु। तर्हि मङ्गलं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघावो
सेव्यतामक्षयो धीरा सश्रियर्चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमः वर्गः स्वर्गवर्गः अत्र सम्पन्नः भवति। तस्य च अस्माकं क्रमे सप्ततितमः पाठः एकसप्ततितमं च पद्यं सम्पन्नम्। शुभदिनं भवतु सर्वेषाम्।